ऋग्वेदोक्तं देवी सूक्तम् ॐ अहमित्यष्टर्चस्य सूक्तस्य वागामृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचौ जगति शिष्टानां त्रिष्टुप् छन्दः देवी महात्म्यपाठे विनियोगः ध्यानम् ॐ सिंहस्ता शशिशेखरामरकतप्रज्ञेष्ठतुर्भिर्भुजैः शङ्खं चक्रधनुः शरांश्च ददति नेत्रे स्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरत्काञ्चीरणनूपुरा दुर्गा दुर्गातिहारिणी भवतु नो रत्नोल्लसत्कुण्डला देवी सूक्तम् ॐ अहं रुद्रेभिरुवसुभिश्चराम्याहमदित्यऋतविश्वदेव्यैः अहमित्रवारुणो बिभर्म्यहम् इन्द्राग्नी अहं श्वानोभा अहं सोममहानसं बिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं ददामि द्रविणं हविष्यमते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रिसङ्गमनि वसूनां चिकितुषि प्रथमयज्ञियानां तां मा देवव्यदधुः पुरुत्र भूरिस्तत्रां भूर्यवेशयन्तीं मयासो अन्नमत्तीयो विपश्यति यः प्राणितीया इमं शृणोत्युक्तम् अमन्तवो मां त उपक्षयन्ति श्रुद्धीवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुत मनुष्येभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्मणं तं ऋषिं तं सुमेधाम् अहं रुद्राय तनोमि ब्रह्मद्विषे सर्वे हन्तवउ अहं जनाय समधं कृणोम्यहं द्यावपृथिवी आविवेश अहं सुवे पितरमस्य मूर्धनमं योनिर्स्पन्तः समुद्रे ततो वीतिष्ठे भुवनानुविश्वो तामों ध्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रावाम्यारभमाण भुवनानि विश्वा परो दिवापर येन पृथिव्यै तावति महिना सम्बभूव।